अत्र पूर्वतनश्लोकः आसीत् त्वं तु कल्पः कविर्दक्षस्य भगो अमृतभाषणः न कर्ता नेहसे किञ्चित् जडोन्मत्तपिशाचवत् पिशाचवत् वर्तसे इति। त्वं हि न पृच्छतां ब्रह्मन् आत्मनि आनन्दकारणं ब्रूहि स्पर्शविहीनस्य भवतः केवलात्मनः। So here, I think पदच्छेदः सुलभः अस्ति। त्वं हि नः पृच्छतां ब्रह्मन् आत्मनि आनन्दकारणं ब्रूहि स्पर्शविहीनस्य भवतः केवलात्मनः। त्वं हि इति पदं जानीमः, हि इति जानीमः, नः नः इति पदरूपं किं भवति? अस्मान् अथवा अस्माकम् अस्माकं नः इत्युक्ते पृच्छताम् इति अस्ति अग्रे। पृच्छताम् इत्यस्य पदं रूपं किं भवति? विभक्तिः लोट् लकार पृच्छतामिति क्रिया नामपदमस्ति। नामपदम् यथा भवतां भवति, भवतां तथा पृच्छताम्। पृच्छतामिति षष्ठीविभक्तिः, षष्ठीबहुवचनं। पृच्छताम् इत्युक्ते प्रश्नं कुर्वन्तां कुरुतां प्रश्नान् ये कुर्वन्ति तेषां ब्रह्मन्, हे ब्रह्मन् इति सम्बोधनं। ब्रह्मन् आत्मनि नमस्कारः ब्रह्मन् इति सम्बोधनम् आत्मनि इति सप्तमी। आत्मनि इत्युक्ते स्वस्मिन् आनन्दकारणं ब्रूहि, आनन्दस्य कारणं ब्रूहि वदतु। स्पर्शविहीनस्य इति षष्ठीविभक्तिः, भवतः इति जानीमः षष्ठी एव। केवलात्मनः, केवलात्मन इत्युक्ते केवलात्मा इत्यपि षष्ठी अस्ति, आत्मनः भवतः केवलात्मनः। केवलस्य अर्थः कः भवति? केवल, कैवल्यम् इति वदन्ति किल, वट् इस् कैवल्यम्? There are only 3 people today, so one of you can participate. All of you can participate. Kevala, Kaivalyam. What is Kaivalyam? One who enjoys happiness in his self, in his atma. Atmalaye sarvada asti. So Swatmani Ananda, Kevala, what is Kevalasya tatha? Kevalasya padasya artha ka? Just Kevala. Only. Only.
ओन्ली उदित शा। नमस्कारः। नमस्कार महोदय। So kevala means only, isolated, alone. That is kevala. इत्येव कैवल्यम् इति कैवल्यं कदाचित् मुक्तिः इत्यपि अर्थः भवति। कैवल्यपदं प्राप्नोति इति शृणुमः। वट् इस् कैवल्यं? कैवल्यपदं प्राप्तवान् इत्युक्ते मोक्षं प्राप्तवान्। वट् इस् कैवल्यपदं? सो इन् सम् केषुचित् मतेषु कैवल्यम् इत्युक्ते that one singular pada, kaivalya padam means that singular parama padam, where there is singularity, padam praptavan iti. So what is that singularity? That is again a different discussion, but here kevala means kevalatmana iti. सः कः कस्य विषये कस्य प्रश्नः अस्ति एषः? कस्य वाणिः? यदुः। यदुना पृष्टः अवधूतः, अवधूतस्य विषये एषा पङ्क्तिः अस्ति अत्र। त्वं हि नः पृच्छतां ब्रह्मन् केवलात्मनः भवतः तव केवलात्मनः, केवलात्मनः स्वस्मिन् केवले स्वयमेव आत्मनः एकः एव आत्मा अस्ति। आत्मा इति स्वयमेव एकः अस्ति, स्वरमणः इति। अन्येषां सम्बन्धः नास्ति आनन्दस्य विषये। भूतग्रामः लोकः कथापि भवतु, कथमपि भवतु, तथापि सः दुःखं न अनुभवति, सर्वदा आनन्दमेव अनुभवति इति तस्य प्रश्नः। इति केवलात्मना भवतः स्वरमणस्य तव स्पर्शविहीनस्य, अत्रापि षष्ठीभक्तिः, स्पर्शविहीनस्य इत्युक्ते स्पर्शविहीन, विहीन इत्युक्ते नास्ति इति, हीन स्पर्शः नास्ति अस्य इति। कस्य स्पर्शः नास्ति? अवधूतस्य। अवधूतः स्पर्शविहीनः अस्ति। No relation. No relation. No attachments. Attachments with attachments with indriyani. He says indriyani. Sparsheenasya bhavata. समीचीनम्। इन्द्रियविषये अथवा भोगासक्तिः नास्ति, तस्य इन्द्रियाणामपि विषये स्पर्शः नास्ति, तस्य विषये आसक्तिः अपि नास्ति, रतिः नास्ति इति। विहीनस्य भवतः केवलात्मनः स्वस्मिन्नेव रतिः अस्ति, तथापि अस्माकं सामान्यजनानां किं भवति? आनन्दकारणम्। अस्माकम् आनन्दस्य कारणं किं भवति? They share with other people. Share. Anybody else want to provide their opinion? अस्माकम् आनन्दस्य कारणानि कानि? What do you enjoy? What makes you happy? इन्द्रियस्य अनुभवम्। इन्द्रियाणि अनुभवः। इन्द्रियाणाम् अनुभवः कथं भवेत्? उदाहरणं किं भवति? अस्माकं दृष्टिः अस्ति, तथा दृष्टिः, दर्शनम् उत्तमं भवेत्, तथा अस्माकं दर्शनम् इत्युक्ते सामान्यतः साम्प्रतं जनानां किं भवति? दर्शनविषये कदा आनन्दः भवति? चलचित्रं, यूट्यूब्, टीवी,
सर्वाणि दृष्ट्वा दर्शं तेषाम् आनन्दः भवति। अनन्तरं पुनः श्रवणस्य कारणं तथैव श्रवणं सुन्दरी कलाकृति गानं शृण्वन् गानं रुचिः अपि रुचिः स्वादः रसः अपि उत्तमः भवेत्। उत्तमं भोजनं इदं सर्वं स्पर्शविहीनस्य इति बहुला आनन्दकारणं। परन्तु अस्य अयम् अवधूतः पूर्वमासीत्। कल्पः दक्षः सर्वमस्ति तस्य सामर्थ्यमस्ति, परन्तु तथापि सः स्पर्शविहीनः। यद्यपि स्पर्शविहीनः तथापि सः आनन्द तथापि आनन्दः अस्ति। तथापि तस्य कारणं किम् इति आत्मनि इत्युक्ते स्वयमेव स्वस्मिन्नेव आनन्दस्य कारणं किम् अस्ति। हे ब्रह्मन् पृच्छतां नः पृच्छताम् इति षष्ठीविभक्तिबहुवचनम् इति उक्तं पूर्वं। पृच्छतां प्रश्नं कुर्वन्तः वयं प्रश्नं कुर्मः। अस्माकं नः अस्माकं तस्य पर्यायपदमस्ति नः। अस्माकं त्वं ब्रूहि अस्माकं पृच्छताम् इत्युक्ते षष्ठीविभक्ति अस्ति, परन्तु अत्र द्वितीय न महोदय, द्वितीय बहुवचनं न, द्वितीयापि भवति। द्वितीय बहुवचनं किं पृच्छतां नः इति अस्माकमपि अस्ति। अस्माकं नः षष्ठी बहुवचनं। पृच्छतामिति षष्ठी बहुवचनमस्ति। पृच्छतां नः पृच्छतां नः इति षष्ठी विभक्तिः द्वितीया विभक्त्यर्थे तत्र प्रयुक्ता अस्ति। द्वितीया विभक्त्यर्थे द्वितीयार्थे षष्ठी विभक्ति can be used in many different, just a generic vibhakti, right? शेषे षष्ठी इति generic. कदाचित् सप्तम्यर्थे प्रयोगः भवति, कदाचित् अन्यासु विभक्तिषु तासु अर्थे प्रयुक्ता भवति। ते नः पृच्छताम्। So we are asking for us, त्वं हि ब्रूहि, त्वमेव वदतु। ब्रह्मन् इति सम्बोधनमस्ति। तत्रापि ब्रह्मन् इति पूर्वमपि ब्रह्मन्, so it's important here. ब्रह्मन् is not an ordinary person. सामान्य पुरुषः नास्ति, अवधूतः। सः ब्रह्मन् ब्रह्मचारी इत्युक्ते ब्रह्मणि चरति इति what is ब्रह्म? ब्रह्म इति पदस्य बहवः अर्थाः सन्ति। यथा ब्रह्म इस् one is that चतुर्मुख ब्रह्म, परब्रह्म, also Veda, Godhead, and also Veda so अत्र ब्रह्मन् वेदवित् अथवा वेदाचरणं यः करोति, वेदस्य अर्थं जानाति इति ब्रह्मन् मुख्यतः। केवलं वेदं जानाति इत्युक्ते वेदः कण्ठीकृतः अस्ति इति न, एवं ब्रह्मस्य ब्रह्मज्ञानमस्ति तस्य इति ब्रह्मन्। श्रीभगवानुवाच। अग्रे पठितुमिच्छति एतं श्लोकम्? अहं पठामि वा महोदय?
श्रीभगवान् उवाच यदुनैवं महाबाहो ब्रह्मण्येन सुमेधसा पृष्टः सभाजिदः प्राह प्रश्रयावनतं द्विजः यदुनैवं महाबाहो ब्रह्मण्येन सुमेधसा पृष्टः सभाजिदः प्राहः प्रश्यावनतं द्विजः पदच्छेदं कृत्वा एकवारं पठामि यदुनैवं यदुना एवं महाबाहो महाबाहः ब्रह्मण्येन सुमेधसा ब्रह्मण्यशब्दं ब्रह्मण्येन सुमेधसा पृष्टः सभाजितः प्राह प्रश्रय अवनतं द्विजः पृष्टवान् इति अर्थः कः पृष्टः अत्र भगवान् उवाच भगवान् श्रीकृष्णः continues to explain to Uddhava that it's what's happened between the Brahman, the sannyasi and the Yadu Maharaja. The Shambhashan Madhyoho, Dvayoho Madhyoho, Kim Shambhashanam Asit iti Bhagavan Uvacha continues to tell Uddhava. So yedu naiva yethana evam mahabhaga brahmanyena sumedasa prishtavan kaha prishtavan yedu raised a question yeduna prishtaha kidrusha yedu mahabhaga brahmanyena sumedasa idu tasya visheshana padani mahabhaga itukte he is महाभाग्यशाली महान भाग्यशाली सुमेधसा इत्युक्ते बुद्धिमान् पंडितः ब्रह्मण्येन इत्युक्ते he respects brahmana he worships or namaskaroti brahmana sarvada so महाभाग ब्रह्मण्येन सुमेधसा ब्रह्मण्येन यदुना एवं पृष्टः एवम् इत्युक्ते गतश्लोके वयं ज्ञातवन्तः किम् इति सः पृष्टवान् कं पृष्टवान् द्विजं ब्राह्मणं पृष्ठः अत्र कर्मणि पदे अस्ति द्विजः ब्राह्मणं पृष्टवान् कीदृशब्राह्मणः सभाजितः प्रश्रय द्विजः सभाजितः इत्युक्ते डिक्षनरि पश्यामि सभाजितः एकनिमिषम् भाग्यशाली ब्रह्मण सन्तुष्टः ब्राह्मणः प्राह he continues to reply so यदुना महाभाग ब्रह्मण्येन सुमेधसा यदुना पृष्टवान् कं पृष्टवान् द्विजं ब्राह्मणं पृष्टवान् कीदृशब्राह्मणः सभाजितः सन्तुष्टः ब्राह्मणः प्राह he started to answer the question what he asked कीदृशं यदु पृष्टवान् अवनतं with नमस्कुर्वन् मुखं bowing his head avanatam bowing his head humble with humbleness yadu asked brahmanah so because of his bhakti dvijaga sandushtha bhavati tadanantaram
द्विजगब्राह्मणः प्राह he started to answer his question इति अर्थः उत्तमस्ति धन्यवादः महोदय any question by anyone on this shloka question clear श्री भगवानुवाच भगवानन्दीवनमालीहरायतः ते भगवान् श्रीकृष्णः इति विष्णुसहस्रनामोक्तिः सः यदुना कृष्णः वदति कं वदति श्रीभगवान् वदति कं प्रति उवाच भगवान् कृष्णः कृष्ण is telling whom उद्धवम् यदुं not yadu uddhava uddhava gita Uddhava, right. Uddhavam. Uddhava Gita is going on in Bhagavata. Right. And in that Bhagavata is also being told by whom to whom? By Shukracharya to Parikshit. Shukracharya to Parikshit. Not Shukracharya. Shukra. No, Shaunak. Not Shaunak. Shukra. महर्षि व्यासमहर्षि पुत्र Shukra Maharshi, Shukracharya to Shukamuni to Parikshit. Right. And before that is also being told by another person, Maitreya to Vidura. Okay? So this is like story inside. Okay? Actually, Shukra is telling this to Janmejaya, right? No, that is Mahabharata. Bhagavata. Okay. Okay. But this is to Parikshit. Okay. That is Shaunaka. You are telling me Shaunaka to Janamejaya, that is in Mahabharata. Mahabharata, only Mahabharata. Bhagavad Purana is to Parikshit. Shukra to Parikshita. But this also, outside this, there is another layer. Maitreya Muni is narrating this to Vidura. Inside that, Shukra Muni is narrating this to Parikshit Maharaj. And then, in that, here we have Bhagavan narrating this part to Uddhava. So Bhagavan Vacha to Uddhava Yaduna evam Mahabhagah Mahabhagah kah atra who is Mahabhagah in this Yaduna Prushtah Yadu Maharajena Prushtah Mahabhagah who is Mahabhaga who is being asked by Yadu ब्राह्मण द्विजः पृष्टः द्विज इस् अत्र अवधूतः स एव द्विजः पृष्टः यदुना स एव महाभागः महाशयः उत्तमः सभाजितः अपि अस्ति द्विजः सभाजितः मीन्स् सत्कृतः पूजितः इति सभाजितः पूजितः इत्युक्ते संस्थितः प्रशंसितः यदुना पूर्वमपि पूर्वेषु श्लोकेषु तस्य द्विजस्य अवधूतस्य स्तुतिः कृता अस्ति पूर्वं यदुना कल्पः दक्षः आनन्दः अस्ति स्पर्शविहीनः इति सर्वं पूजितः स्तुतिः कृता अस्ति तथा इदं द्विजः
प्रार्थितः प्राह प्राह इत्युक्ते वदति किं वदति कं वदति प्रश्रयावनतं प्रश्रय तथा प्रश्रयेण अवनतम् अवनतम् अथवा नतम् इति जानीमः what is अवनतम् bowing down. नत इति न Nata. नमस्कृतः Avanata. प्रणतः अवनतः Pranata. कथं प्रणतः अवनतः अस्ति प्रश्रयेण प्रश्रय प्रश्रय Humble, humility. प्रश्रयेण अवनतः अस्ति तस्य शिरः यदोः शिरः तं द्विजः प्राह यदुना इति तृतीयाविभक्ति अस्ति अन्ये अत्र पदद्वयमपि तृतीयान्तम् अस्ति यथा ब्रह्मण्येन तथा सुमेधसा इति सुमेधसा यस्य Intelligence. Medasa. मेधाः यस्य मेधाः सम्यक् अस्ति मेधा मीन्स् बुद्धिः इंटेलिजेंस मेधाशक्तिः यस्य मेधाः सम्यक् अस्ति सः सुमेधाः सुमेधसा यस्य बुद्धिः उत्तमा अस्ति तेन यदुना यदु महाराज नाट् सामान्य पुरुषः नास्ति सोऽपि बहु बुद्धिमान् शास्त्रज्ञः स्वयमेव शास्त्रज्ञः अस्ति तेन पृष्टं ब्रह्मण्येन what is ब्रह्मण्य महोदय said what is ब्रह्मण्य ब्राह्मणे तस्य ब्राह्मणेषु ब्राह्मणजनेषु तस्य यदोः भक्तिः अस्ति भक्ति इत्युक्ते पूजाभावः ब्राह्मणजनेषु इति एकः अर्थः अथवा ब्रह्मणि अपि ब्रह्मणि इत्युक्ते देवे भगवती तस्य भक्तिः अस्ति अथवा ब्रह्मण्यः इत्युक्ते ब्राह्मणेषु हितं करोति इति हितम् अपेक्षते इति सः ब्रह्मण्यः why is यदु ब्रह्मण्य why he should be ब्रह्मण्य राजा अस्ति सः ब्राह्मणजनेषु तस्य भक्तिः भवेत् अनन्तरं हितकरणस्य बुद्धिः अपि भवेत् तस्य इत्येव क्षत्रियाणां धर्मः ब्राह्मणजनपालनं सज्जनानां पालनं केवलं ब्राह्मण इति who is actually ब्रह्मचारिणः भवन्ति तेषां गौरवं कर्तव्यमिति क्षत्रियधर्मः इदमेवं महाभागो ब्रह्मण्येन सुमेधसा पृष्टस्य भाषितः प्रश्रयावनतं द्विजः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्रह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मणप्रियः सहस्रनाम Yadu. Anybody remember who is Yadu? Let us say, I think Devayani's Son. Shloka. no. What's her name? I think this is English version. Sarmishta's son? No. Devayani's son. Okay. This one we missed.
Yeah, Right? because I came 5 minutes late. I thought you already finished 29. No, yeah, this one was over last time. Tum tu kalpa. Yeah. 28 was last. Yeah. 29 missed. Tamattu. पठितुमिच्छति कोऽपि? अहं पठामि. जनेषु दह्यमानेषु कामलोभदवाग्निना न तप्यसेऽग्निना मुक्तो गङ्गाम्भस्थ इव द्विपः न तप्यसेऽग्निना मुक्तो गङ्गाम्भस्थ इव द्विपः. सो जनेषु दह्यमानेषु कामलोभद अवाग्निना कामलोभद अवाग्निना न तप्यसे अग्निना मुक्तः गंगाबह स्थ इव द्वीपः. जनेषु among पदं दह्यमानेषु सप्तमी जनानां मध्ये जनानां मध्ये जनाः कीदृशाः सन्ति? दह्यमानाः सन्ति. दह्यमानाः इत्युक्ते even while they are burning burning. So दह्य इति कीदृश प्रयोगः अस्ति? कर्मणि कर्तरि दह्यमान कर्तरि न केवलं दह्य इति. दह्य दहति. It's from दहति इति क्रियापदमस्ति. सम्यक्. भवति दह्य यथा करोति इति कार्ये भवति. is making someone to do it, so it's no, not making someone. दाहयति दह्यते आत्मनेपदी दह्य आत्मनेपदी अस्ति किन्तु अत्र यत् वडुदप्प अस्ति न दह्य एषः दह्यपदार्थः अस्ति. What is the meaning? कर्मणि प्रयोगः अस्ति दह्यमानेषु. The people burnt by दवाग्निना. So दह्य अत्र कर्मणि प्रयोगः अस्ति. कार्य अस्ति. कार्य. What are other examples for this? Yapatya दह्य कार्य. यत् महोदय yat. This is studied right in the Pradanta. they are Pradantas. Pradantas. For example, you remember Dahya. Yat Patay. Shatrant? No, not Shatrant. Yeah. Like a karya is there. Like pranamya, Mahoday? Pranamya. Not pranamya. Pranamya is the other one, right? It's the lep. It's a lap. It's a lap. What about nritya, Mahoday? Nritya. Okay, so you can find out. But so here the dahyam is karmani. So janeshu dahyamaneshu, they are being burnt. In the people, means amongst the people who are being burnt. They are not burning themselves. They are being burnt. Janeshu dahyamaneshu. Kena
दह्यमानाः सन्ति केन दह्यमानाः वर्तन्ते जनाः कामलोभदवाग्निना कामलोभदवाग्निना काम अपि अस्ति लोभ अपि अस्ति दवाग्नि अग्निः अस्ति some kind of fire agni what kind of fire davagni what is davagni davagni अथवा davagni is forest fire वनस्य अग्नि वने अग्नि भवति अरण्ये अग्नि भवति दवाग्नि इत्युच्यते forest intense fire महोदय no not intense forest in the recently happened in the LA right that forest LA, so davagnina but this is not actual forest fire. Forest fire is, yes, it is very difficult to control. Intense, yes, it is intense and difficult to control because it has to either rain has to stop it or we have to pray. Davagni. So, but this intense fire is not actual intense fire here. Kasya davagni asti kama lobha. Kama ityukte ichha. Lobha. Lobha is greed. So kama, ichha and lobha, greed. So these kind of these are the agni, mahagni or davagni. Tena dahyamanaha santi janaha. With this kama lobha teshu patantaha janaha dahyamanaha vartante. So they get burnt because dukkham anubhavanti janaha. Parantu ayam पुनः अत्र यदोवचनमस्ति एतत् न तप्यस्य अग्निना मुक्तः गङ्गाम्भस्थः इव द्विपः परन्तु त्वमित्युक्ते अवधूतः न तप्यसे त्वं तु न तप्यसे तव तु दहनं न भवति त्वं तु दह्यमानः न भवसि कथम अग्निना मुक्तः गंगाम्बस्थ इव द्विपः त्वं तु अग्निना मुक्तः न तप्यसे अग्निः तव किमपि क्लेशं न करोति कथं गंगाम्बस्थः गंगा इति नदी गंगा नदी अम्बः अम्भस् पदमस्ति अम्भ जलं गङ्गाजले गङ्गाजले स्थः इत्युक्ते स्थितः गङ्गाजले स्थितः इति अत्र गङ्गाम्भस्थः गङ्गाजलस्थः इति समस्तपदम् अत्र वर्तते गङ्गाम्भस्थः गङ्गाजले स्थितः गङ्गाजलस्थः द्विपः इव द्विपः एलिफेण्ट् किमर्थं द्विप इत्युच्यते जलं पिबति द्वाभ्यां नासाभ्यां जलं पिबति रक्षणार्थं द्वीपगजः गङ्गाजले स्थितः दवाग्नि तः रक्षणार्थं
गजः गङ्गाम्बस्थः सरि गङ्गाजले अस्ति गङ्गाजले स्थितः तो गङ्गाजले यदि दीपः गजः तिष्ठति चेत् तर्हि परितः अग्निः भवति चेदपि तस्य किमपि न करोति, क्लेशः न भवति तस्य। सः तु मुक्त एव सन्तुष्टः आनन्दितः तत्र आनन्देन तिष्ठति गजः तथा। So when an elephant is in the water, so even though the whole around it city is burning or Agni, this forest is burning, it is not going to touch that Dipa, Gaja. So like that, you are also Avadhuta, standing or living in the middle of this Loka, in which all the Janas, all the Loka, all the people are being Dukkha Piditaha. They are burnt or they are having trouble with, grieved with this Kama Lobha Dava. Kama Lobha, with these different attachments or these Rishadvarga Asanti, and they have fallen to it and they are being Piditaha Santi. But you are even surrounded by such a situation, you are not touched by this. You are untouched. So Tava Ananda Karanam Vadatu iti. So how is it possible? How are you like this, happily living here? इति पृष्टः सभासितः पुनः प्रश्रयावन्तं द्विजः प्राह। इदानीम् अवधूतगीतारम्भः। श्रीब्राह्मण उवाच सन्ति मे गुरवो राजन् बहवो बुद्ध्युपाश्रिताः यतो बुद्धिमुपादाय मुक्तोटामीह तान् शृणु। ब्राह्मण उवाच स अवधूतः उवाच वदति किं वदति? सन्ति मे गुरवः राजन्, हे राजन्, हे दुराज, मम मे मम गुरवः सन्ति बहवः. My teachers are many. Guru means, what is Guru here? I think nature. Guru शब्दस्य अर्थः Oh, Guru, who removes darkness. ज्ञानप्रदाता ज्ञानं ददाति इति गुरवः. So Guru who removes darkness. Also Guru, just the meaning of the word itself is, we know Guru Graha, which is the heaviest, bigger, or who is Pujaniyah iti. Atra Guravah, at yena jnanam sampaditam asti te bahavah santi rajan iti. बहवः बुद्ध्युपाश्रिताः, बुद्धि उपाश्रिताः इति अस्ति. बुद्धि उपाश्रिताः बुद्ध्या एव उपाश्रिताः इति. बुद्ध्या उपाश्रिताः, पुनः समस्तपदं बुद्ध्युपाश्रिताः, बुद्धि प्लस् उपाश्रिताः, बुद्धि सिद्धि विग्रहपदम् अस्ति. बुद्ध्या तृतीय. बुद्ध्या इत्युक्ते मनसा. Mana buddhi is not same, but just for our understanding purpose. Buddhya upashritaha ityukte mama manasa eva upashritaha. Means I didn't go formally to the class and then study with
to those gurus, under those gurus. Buddhya, with my own understanding. Mama buddhya eva, mama manasa eva, upashritaha. Upashrita means ashritaha. Followed them. Followed. With my own, using my own buddhi, own intellect, own understanding. I understood, I followed these gurus. बुद्धिपाश्रिताः यतः बुद्धिम् उपाता यतः इत्युक्ते येन कारणेन बुद्धिम् उपादाय बुद्धिम् इत्युक्ते विवेचनशक्तिम् धर्माधर्म विवेचनशक्तिम् अथवा कर्माकर्म विवेचनशक्तिम् उपादाय इत्युक्ते सम्पाद्य इत्युक्ते सङ्ग्रहं कृत्वा सङ्गृह्य मुक्तः अटामि इह इत्युक्ते अस्मिन् लोके मुक्तः अटामि चरामि मुक्तः इत्युक्ते पुनः क्लेशमुक्तः चरामि तान् शृणु तान् इत्युक्ते गुरवः ये सन्ति तेषां विषये शृणु महोदय पुनः वदतु अटामिह इत्युक्ते किम् अटामि प्लस् इह अटामि प्लस् इह रैट् अटामि यु नो अटामि मीन्स् चरामि ओके चरामि भ्रमणं करोमि इह मीन्स् इहलोके अटति अटति अटामि चरामि इह इत्युक्ते अत्र इहलोके अस्मिन् लोके तान् गुरूणाशये शृणु. So there are many gurus, many teachers for me, which I understood by my own understanding. So then, by that reason, I have obtained buddhi, a good ability to know how to behave in this world, what is good, what is bad. That kind of buddhi I have got. So because of that, I am mukta. I'm unattached, that is mukta, and it's released, right? Released, and atami. So I just go around anywhere, everywhere in this shloka. So I'm going to tell about it. Tesham Shri. Listen to. महोदय प्रथमपङ्क्त्याम् अन्तिमपदे मुद्रणदोषः अस्ति वा उपाश्रितः अस्ति अपश्रितः बुद्ध्युपाश्रितः अस्ति बुद्ध्युपाश्रितः it should be बुद्ध्युपाश्रितः बुद्ध्युपाश्रिताः you also see it, right? बुद्ध्युपाश्रितः पृथिवी वायुराकाशम् आपो अग्निश्चन्द्रमा रविः कपोतो अजगरस्सिन्धुः पतङ्गो मधुकृद्गजः. So he is going to list out. 32 you skip 32. 32 skipped again? Yeah. This is 32, right? This is 32. This is 32. Oh, Kshameta. Yeah, this 32 is written on the top. It's 33 to 35. So after 33 to 35, yeah, आवलिः अस्ति, गुरूणाम् आवलिः.
पृथिवी वायुराकाशम् आपो अग्निश्चन्द्रमा रविः कपोतो अजगरः सिन्धुः पतङ्गो मदकृद्गजः मधुवा हरिणो मीनः पिङ्गला कुररोर्भकः कुमारी शरतत्सर्प ऊर्णनाभिः सुपेशकृत् एते मे गुरवो राजन् चतुर्विंशतिराश्रिताः शिक्षावृत्तिभिरेतेषाम् अन्वशिक्षं यहात्मनः चतुर्विंशतिराश्रिताः तथा चतुर्विंशतिः गुरवः सन्ति तेषां वर्णनम् एवं विद्यते यथा पृथिवी फस्ट् वन् इस् पृथिवी अत्र पृथिवी माता अनन्तरं वायुः आकाशं पृथिवी वायुः आकाशम् आपः अग्निः चन्द्रमाः रविः कपोतः अजगरः सिन्धुः पतङ्गः मधुकृद् गजः इति सन्ति सॉरी पृथिवी नो भूमि वायुः आकाशम् आपः अग्नि so these one two वायुः आकाश 3 आपः अग्नि इति पञ्चभूतानि महाभूतानि पञ्चमहाभूताः पृथिवी वायुराकाशम् आपः अग्निश्चन्द्रमा अग्नि अनन्तरं चन्द्रमाः चन्द्रः रविः सूर्यः कपोतपक्षी अजगरः सर्पः सिन्धुः समुद्रः पतङ्गः पतङ्गः कीटः अस्ति पतङ्गः मधुकृत् मधु करोति इति मधुकृत् गजः पतङ्ग इत्युक्ते किं महोदय which falls into fire अनन्तरं मधुः is मधु आहरति इति आहरति इत्युक्ते संग्रहणं करोति महोदय मधुं ग्रहणं करोति मधु नाट् मधु मधु नाट् मधु कुमारी भगिनी प्रश्नः बटर्फ्लै वा मधु यः व्याधः मधुग्रहणं करोति वनेषु गत्वा मधुहारी इति like a beekeeper who extracts the madhu out of the honey comb madhu haranam karoti 14 harinah mrugah महोदय मधुः धा it's I mean like it's madhuha madhu plus harati iti यदि पापः इति पापहरणं करोति तत् मधुः हरिणः मृगः मृगः is the deer मीनः मत्स्यः पिङ्गला इति तस्य महिलायाः नाम वुमन् पिङ्गला इति
अग्रे कथा आगच्छति Singular somebody some woman's name पुररः पुरर इति पुनः एकः पक्षी वर्तते पुररः 16 17 अर्भकः अर्भकः मीन्स् अर्भकदान्ति वा अर्भ शिशुः शिशुः usually like very young called arbaka. Then kumari means kanya girl 20. Sharakrit sarpah, there the ajagara is like a what is ajagara, that big serpent. What is the big serpent called? Python. Atra sharakrit is shara is arrow. Saran karoti iti sharakrit. Karoti sah nirmati. Saran nirmati. Shara is bana nirmati iti sharakrit. Bana nirmata. Shana nirmata. Yeah, like a ayaskara iti like a, what is it called in English? One who works with metals. Sharakrit. Then 22. Sarpah. Sarpa means again. Mother, पुनः वदतु शरकृत् इत्युक्ते किं Sharakrut means shara means bana, right? The arrow. Oh, okay. Asharam. Okay. So Sharakrut, bana, one who makes bana. So like one who works with metals, right? I forget what is that called in English. No. Metals. One who makes these metal pots and. Lohasmith. Correct. Lohasmith. Ironsmith. Correct. Ironsmith. Sharakrit, Sarpaha, 22. Sarpa and Ajagara, they are different. Right? Ajagara is like a python. Sarpa is one which moves. Sarpa. Sarati iti sarpa. Serpent. Unanadhihi. Spider. Spider. Why is it Unanadhi? Why is it called Unanadhi? The poison is on the top of the head. Huh? Nabi. Moves around his nabhi. So Nabhi, so it is said, I don't know exactly, it is said that from its Nabhi the Urna comes out. That Urna is the thread. Urna is wool. Wool. Yeah. Okay. Wool is like a thread here. So the thread comes out of its Nabhi. That Urna Nabhi, spider. And Supesha Krit, 24. Supesha Krit. Punah Krit iti asti. Pesha. What is Pesha? Supesha is like Sundara Vesha. Pesha is like Vesha. Vesha or Rupa. Pesha. Supesha Krit. Sundara Rupa iti. Sundara Rupa. Bhangah iti. Atra artha bhavati. So, Kita, the one, Kitasya Sundara Rupam Karoti iti. Yada Bhrunga Adau कीटरूपे भवति खलु कीटरूपे
like the butterfly, Bhrunga, butterfly, initially it's in a kita, or it's like a worm. So that turns into a Bhrunga. So that is Supesha Krit, because it creates that thing around it, Supesha, that avaranam around it. A cocoon, Mahoday. Chrysalis. Changing itself into Bhrunga, Supesha Krit. So एते मे गुरवः राजन् हे गुरवः इति चतुर्विंशतिः आश्रिताः शिक्षाः वृत्तिभिः एतेषां what is saying is एते मे गुरवः एते सर्वे चतुर्विंशतिः गुरवः सन्ति राजन् आश्रिताः शिक्षाः वृत्तिभिः शिक्षाः आश्रिताः वृत्तिभिः एतेषाम् अन्वशिक्षं यः आत्मनः पुनः यः अस्ति यः इत्युक्ते अस्मिन् लोके अत्र आत्मनः अन्वशिक्षम् एतेषां वृत्तिभिः एतेषां वृत्तिभिः एतेषां वृत्तिभिः मीन्स् एतेषाम् एते गुरवः सन्ति तेषां वृत्तिभिः वृत्ति वट् इस् वृत्ति वर्तनम् आचरणम् एतेषाम् आचरणेन वृत्तिभिः तेषां वर्तनं कथमस्ति तत्सर्वं दृष्ट्वा शिक्षाः अन्वशिक्षम् आत्मनः आत्मन इत्युक्ते मम स्वस्य शिक्षाः अन्वशिक्षम् आश्रिताम् इत्युक्ते एतेषाम् एते गुरवः सन्ति एते सर्वे पदार्थाः सन्ति तेषु आश्रिताः गुणाः सन्ति तेषु आश्रिताः तत्र गुणाः इत्युक्ते धर्माः सन्ति तेषाम् आचरणं कथं भवति वृत्तिः कथं भवति तत् दृष्ट्वा शिक्षाः अन्वशिक्षं शिक्षा इत्युक्ते पुनः मम शिक्षा अध्ययनं वाट् ऐ लर्न् टु कथम् आचरणं करणीयमिति शिक्षा इत्यत्र आकारान्तस्त्रीलिङ्ग बहुवचनमस्ति शिक्षाः बहु द्वितीयान्तपदं द्वितीयाविभक्त्यन्तपदं बहुवचने शिक्षाः शिक्षां शिक्षाः शिक्षाः इत्युक्ते यत् ज्ञानमस्ति और वाट् इस् टु बि लर्न्ड् ज्ञातव्यमस्ति तत्सर्वं शिक्षाः इति पुनः देर् आर् मल्टिपल् शिक्षा रैट् फ्रम् ईच् आफ् देम् तत् आचरणं दृष्ट्वा शिक्षाः अन्वशिक्षं मीन्स् ज्ञातवान् इति तस्य वचनं so now he is going to explain now one by one 24 of them what he learned from each of them astu viramamah adya it seems quite interesting धन्यवादः धन्यवादः